Vedantika from first year BMS going to recite shlokas from 31 to 35 from the chapter Annaswarupi Adhyaya. यश्चाग्रे यौषधकाम यथा साधितभृष्टाण्डुलं विपरीतो गुरुशिरं मांसधैर्यश्च साधितः बृहणं प्रीणनो वृश्च चक्षुयो व्रणहररसः वातानुलोमिकौलाथ्यो गुल्मतूनि प्रतूनिजित तिलपिन्याकविकृति शुष्कशाकं विरूढकम शाण्डाडाकीवटकं दृक् नन्दोशलं गलपण्गुरुः श्रंशुत्रुट्लमहारहः पाणकं प्रीणनं गुरुः विष्टं विमुत्रलं हृदयं यथा द्रव्यगुणं च तत्. थैंक यू.